गुरुभ्यो नमः श्रीमद्भगवद्गीताध्यायं क्षेत्रक्षेत्रज्ञविभागयोगं श्लोकम् ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्मण सत्तन्नासदुच्यते ఏది తెలుసుకోవలసిన బ్రహ్మస్వరూపము దేనిని తెలుసుకుని మానవుడు అమృత స్వరూపమగు మోక్షమును పొందుతాడో దానిని వివరముగా చెప్పుచున్నాను అది ఏ సత్ అసత్లకు అతీతముగా ఉండే ఆదిరహిత పరబ్రహ్మ జ్ఞేయం జ్ఞేయం तत् ज्ञेयं यत् तत् ज्ञेयं यत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते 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 ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परम् अनादिमत्परं ब्रह्मा ब्रह्मा अनादिमत्परं ब्रह्मा अनादिमत्परं ब्रह्म न न सत्यन्न सदुच्यते सत्य सदुच्यते न सदुच्यते न सन्न सदुच्यते अनादिमत्परं ब्रह्म न सत्त्व सदुच्यते अनादिमत्परं ब्रह्म न तन्न सदुच्यते ज्ञेयम् ज्ञेयम् यत्तत्प्रवक्ष्यामि यत्तत्प्रवक्ष्यामि ज्ञेयं यत्तत्प्रवक्ष्यामि ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते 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 ज्ञेयं यत्तत्प्रवक्ष्यामि प्रवक्ष्यामि यज्ञत्वामृतमश्नुते ज्ञेयं यत्तत्प्रवक्ष्यामि प्रवक्ष्यामि यज्ञत्वामृतमश्नुते अनादिमत्परम् अनादिमत्परं ब्रह्म ब्रह्म अनादिमत्परं ब्रह्म अनादिमत्परं ब्रह्म न न सत्तन्ना सदुच्यते सत्तन्ना सदुच्यते न सत्तन्ना सदुच्यते

ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म अनादिमत्परं ब्रह्म न स सदुच्यते न स सदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म अनादिमत्परं ब्रह्म न स तन्न सदुच्यते न सत् ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न स तत्तनासदुच्यते अनादिमत्परं ब्रह्म न सत्यसदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न स सदुच्यते अनादिमत्परं ब्रह्म न सत् सदुच्यते ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न स सदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्ना सदुच्यते ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न स सदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञत्वा अनादिमत्परं ब्रह्म न सत् सदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञत्वा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं अनादिमत्परं ब्रह्मण सत् तन्नासदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते अनादिमत्परं ब्रह्मण सत्तन्ना सदुच्यते अनादिमत्परं ब्रह्मण सत् तन्ना सदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते अनादिमत्परं ब्रह्मण सत्तन्ना सदुच्यते अनादिमत्परं ब्रह्मण सत्तन्ना सदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञमश्नुते अनादि ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञत्वा मृतमश्नुते अनादिमत्परं ब्रह्मण सत् तन्ना सदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञत्वा मृतमश्नुते अनादिमत्परं ज्ञेयं यत्तत् प्रवक्ष्यामि भान यज्ञत्वा मृतमश्नुते अनादिमत्परं ब्रह्मण सत् तन्न सदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते अनादिमत्परं ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते अनादिमत्परं ज्ञेयं यत्तत्प्रवक्ष्यामि ज्ञेयं यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्मण सत्तन्ना सदुच्यते ज्ञेयम् यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते अनादिमत्परम् ब्रह्मण सत्तन्ना सदुच्यते सर्वम् श्रीकृष्णार्पणमस्तु